Bhagavad Gita chapter 2 text 33। अथ अथ चेत् चेत् अथ चेत् अथ चेत् त्वं त्वं अथ चेत् त्वम् अथ चेत् त्वम् इमं इमं धर्म्यं धर्म्यम् इमं धर्म्यम् इमं धर्म्यम् अथ चेत्त्वम् इमं धर्म्यम् अथ चेत्त्वम् इमं धर्म्यम् अथ चेत्त्वम् इमं धर्म्यम् सङ्ग्रामं सङ्ग्रामं न करिष्यसि करिष्यसि सङ्ग्रामं न करिष्यसि सङ्ग्रामं न करिष्यसि सङ्ग्रामं न करिष्यसि। अतः चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि। अतः चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि। अतः चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि। तथ तथ स्वधर्मं स्वधर्मं कीर्तिं कीर्तिं च ततः स्वधर्मं कीर्तिं च ततः स्वधर्मं कीर्तिं च ततः स्वधर्मं कीर्तिं च हित्वा हित्वा पापं पापम् अवाप्स्यसि अवाप्स्यसि हित्वा पापम् अवाप्स्यसि हित्वा पापम् अवाप्स्यसि हित्वा पापम् अवाप्स्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अतः चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अथ चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अथ चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि। ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। हरे कृष्ण।